वेदाति पर्याप्त्यानन्तरायाय सदनस्वोऽपि विराट्रोत्तरनहर्भवति सर्वस्यात्यै सर्वस्य नित्यै सर्वमेवात्मापि संमन्यते शतं जीव शरतो वर्तमान इत्यभिनिगमो भवति मरुतयेन वर्धयन्ति शतमेन देव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घायुः पवगवगवगव पवमागवमा पवगवमा पवमद्गवमद्गवगव पवमा पूमागवमा नवगव पवमा पवमद्गवमद् नवगव पवमा धूताय क्षतो जगमनि जग जगमा पदमा निज जग पदमा जगमत् पदमत् निज जग पदमा धूताय क्षतो सरेरसरि चिकिमा चिकिमा निग चिग चिकिमा चिकिमत् चिकिमत् निग चिग चिकिमा धूताय क्षतो सतमानं आयुषायुः पुरुषस्येन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति समस्ताः सुखिनो भवन्तु। కిషోర్ గారు స్టేజ్ మీదకి రావాల్సిన ప్రార్థన.